श्रीमद् वाल्मीकि रामायणं अरण्यकाण्डं चतुर्दशः सर्गः कराभिगमन कालिक दुर्निमित्तानि दक्षिणबाहु स्फुरणादिना स्वस्य जयप्राप्तिं च लक्ष्मणाय शंसन् रामस्तं सीतया सह गुहां प्रवेष्टुमादिशत् रामसमर दिदृक्षुषु देवगन्धर्वादिषु गगनांगन संप्राप्तेषु सन्नद्धं करबल रामम् अभिगच्छति आश्रमं प्रतियाते तु करे कर पराक्रमे तानेव उत्पातिकान् रामः सह भ्रात्रा ददर्शः तानुत्पातान् महाघोरान् रामो दृष्ट्वा अत्यमर्षनः प्रजानां महितान् दृष्ट्वा वाक्यं लक्ष्मणमब्रवीत् इमान् पश्य महाबाहो सर्वभूतापहारिणः समुत्थितान् महोत्पातान् संहर्तुं सर्वराक्षसान् अमीरुधिरधारास्तु विसृजन्ते करस्वनाः व्योम्नि मेघा विवर्तन्ते पुरुषा गर्दबारुणाः मधुमांश शरा सर्वे मम युद्धाभिनन्दिताः सधूमांश शरा सर्वे मम युद्धाभिनन्दिताः रुक्मपृष्ठानि चापानि विचेष्टन्ते विचक्षण यादृशा इह कूजन्ति पक्षिणो वनचारिणः अग्रतो नो भयं प्राप्तं संशयो जीवितस्य च संप्रहारस्तु सुमहान् भविष्यति न संशयः अयं याख्याति मे बाहुः स्फुरमानो मुहुर्मुहुः सन्निकर्षे तु न शूर जयं शत्रोः पराजयं सुप्रभं च प्रसन्नं च तव वक्त्रं हि लक्ष्यते उद्यतानां हि युद्धार्थं येषां भवति लक्ष्मण निष्प्रभं वदनं तेषां भवत्यायुः परिक्षयः रक्षसां नर्दतां घोरः श्रूयतेयं महाध्वनिः आहतानां च भेरीणां राक्षसैः क्रूरकर्मभिः अनागतविधानं तु कर्तव्यं शुभमिच्छया आपदा शङ्कमानेन पुरुषेण विपश्चिता तस्मात् गृहीत्वा वैदेहीं शरपानिर्धनुर्धरः गुहामाश्रय शैलस्य दुर्गां पातपसङ्कुलां प्रतिकूलितुं मिच्छामि न हि वाक्यमिदं त्वया शापितो मम पादाभ्यां गम्यतां वत्स च माचिरं त्वं हि शूरश्च बलवान् हन्यायेतान्न संशयः स्वयं निहन्तुमिच्छामि सर्वानेव निशाचरान् एवमुक्तस्तु रामेण लक्ष्मणस्सह सीतया शरानादाय चापं च गुहां दुर्गां समाश्रयत् तस्मिन् प्राविष्टे तु गुहां लक्ष्मणे सह सीतया हन्त निर्युक्तमित्युक्त्वा रामः कवचमाविशत् सतेनाग्नि निकाशेन कवचेन विभूषितः बभूव रामस्तिमिरे महानग्निरिवोत्तितः स चापमुद्यम्य महच्छरानादाय वीर्यवान् सबभूवान् स्थितस्तत्र ज्यास्वनैः पूरयन् दिशः ततो देवा स गन्धर्वा सिद्धाश्च सहचारणैः समेयुश्च महात्मानो युद्धदर्शनकाङ्क्षया ऋषयश्च महात्मानो लोके ब्रह्मर्षि सत्तमाः समेत्य चोतुस्सहितांस्तम् अन्योन्यं पुण्यकर्मणः स्वस्ति गो ब्राह्मणानां च लोकानां चेति संस्थिता जयतां राघवो युद्धे
अपौलस्यान् रजनीचरान् चक्रहस्तो यथा युद्धे सर्वान् असुरपुङ्गवान् एवमुक्त्वा पुनः प्रोचुरालोक्य च परस्परं चतुर्दशसहस्राणि रक्षसां भीमकर्मणाम् एकश्च रामो धर्मात्मा कथं युद्धं भविष्यति इति राजर्षयः सिद्धाः सगनश्च द्विजशबाः जातकौतूहलस्तस्तुर्विमानस्थाश्च देवताः आविष्टं तेजसा रामं सङ्ग्राम शिरसि स्थितं दृष्ट्वा सर्वाणि भूतानि भयाद्विव्यतिरेतदा रूपमप्रतिमं तस्य रामस्याक्लिष्टकर्मणः बभूव रूपं क्रुद्धस्य रुद्रस्येव महात्मनः इति सम्भाष्यमाणे तु देवगन्धर्वचारणैः ततो गम्भीरनिह्वादं घोरचर्मायुधस्त्वजम् अनीकं यातु धानानां समन्तात् प्रत्यपद्यत वीरालापान् विसृजताम् अन्योन्याम् अभिगच्छताम् पापानि विस्फारयताम् जृम्भया चाप्य भीक्ष्णशः विप्रगुष्टस्वनानां च दुन्दुभिश्चापि विघ्नताम् तेषां सुविपुलः शब्दः पूरयामास तद्वनं तेन शब्देन विस्त्रस्तास्त्रासिता वनचारिणः दुद्रुवुर्य अत्र निःशब्दं पृष्ठतो नावलोकयन् तच्चानीकं महावेगं रामं समनुवर्तत द्रुतनानाप्रहरणं गम्भीरं सागरोपमं रामोऽपि चारयन् चक्षुः सर्वतो रणपण्डितः ददर्श स्वरसैन्यं करसैन्यं तद्दुद्धायाभिमुखेर्गतः नितत्य च धनुर्भीमं तूण्याश्चोद्धृत्य सायकान् कोधमाहार यत्तीव्रं वदार्थं सर्वरक्षसां दुष्प्रेक्ष्यश्चाभवत् क्रुद्धो युगान्ताग्निरिवज्ज्वलन् तं दृष्ट्वा तेजसाविष्टं प्राप्य तन्वन देवताः तस्य रुष्टस्य रूपं तु रामस्य ददृशे तदा दक्षस्येव क्रतुं हन्तुम् उद्यतस्यपि नाकिनः आविष्ट तेजसां रामं सङ्ग्रामं शिरसि स्थितं दृष्ट्वा सर्वाणि भूतानि भयार्तानि दुद्रुवुः तत्कार्मुकैराभरणे रतैश्च तद्वर्मभिश्चाग्नि समानवर्णैः बभूव सैन्यं पिशिताशनानां सूर्योदये नीलमिवाब्रजालम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे चतुर्दशः सर्गः।